दशश्लोक्याः चतुर्थं श्लोकं पठामः। न साङ्ख्यं न शैवं न तत्पाञ्चरात्रम् न जैनं न मीमांसकादेर्मतं वा। विशिष्टानुभूत्या विशुद्धात्मकत्वात् तदेको वशिष्ठः शिवः केवलोऽहम्। न च विधिशेषत्वात् श्रुतिर्न ब्रह्म प्रतिपादयतीति मीमांसकमतं युक्तम्। अत्र मीमांसकानां मतं पूर्वपक्षत्वेन अनूद्य निराक्रियते। मीमांसकाः वदन्ति तत्त्वमसि इत्यादीनि वेदान्तवाक्यानि विधिशेषाः। विधिशेषत्वात् तेषां स्वार्थे प्रामाण्यं नास्ति। विधिशेषत्वात् श्रुतिः इत्युक्ते तत्त्वमस्यादीनि वाक्यानि जीवब्रह्म ऐक्यप्रतिपादकानि वेदान्तवाक्यानि ब्रह्म न प्रतिपादयति। तेषां स्वार्थभूते ब्रह्मणि तेषां तात्पर्यं नास्ति इति मीमांसकमतम्। एवं मीमांसकाः वदन्ति एतत् मतं न युक्तम्। कुतो न युक्तम्? असिद्धत्वाद् विधिशेषत्वस्य तत्त्वमस्यादिवाक्यानां विधिशेषत्वम् असिद्धम्। तत्त्वमस्यादिवाक्यानि विधिशेषाणि इत्येतत् असिद्धम्। नाम तत्र किमपि प्रमाणं नास्ति। इदानीं पूर्वपक्षी ब्रूयात् पूर्वमीमांसायाम् अर्थवादाधिकरणम् इति किञ्चिदधिकरणं वर्तते। तस्मिन् अधिकरणे किं निश्चितम् इति चेत् वायुर्वैक्षेपिष्ठा देवता इत्येवमादीनां वाक्यानां स्वार्थे प्रामाण्यं नास्ति। तर्हि कुत्र एतेषां प्रामाण्यम् इत्युक्ते विधिशेषतया एव एतेषाम् अर्थवादवाक्यानां प्रामाण्यम्। इत्युक्ते कस्यचित् कारकस्य कर्मणः वा विहितस्य स्तुतिरूपेण
एतेषां प्रामाण्यं वर्तते। स्तुतित्वेन कर्मणः कर्मसम्बद्धस्य कस्यचित् कारकस्य वा स्तुतित्वेन एतेषां वाक्यानां प्रामाण्यं न तु स्वातन्त्र्येण एतेषां प्रामाण्यं वर्तते इति अर्थवादाधिकरणे निर्णीतम्। तदेव अर्थवादाधिकरणे यन्निर्णीतं तत् अत्रापि नाम तत्त्वमस्यादिवाक्येषु अपि सः एव न्यायः सञ्चारणीयः इति पूर्वमीमांसकाः ब्रूयुः। नाम यथा अर्थवादानां स्वार्थे प्रामाण्यं नास्ति तथैव तत्त्वमस्यादीनां वाक्यानामपि स्वार्थे प्रामाण्यं नास्ति, विधिशेषत्वेन एव तेषां प्रामाण्यं वक्तव्यम् इति। अर्थवादवाक्यानि वायुर्वै क्षेपिष्ठा देवता इत्यादीनि वाक्यानि तु स्तुतित्वेन प्रमाणानि भवन्ति। तथैव तत्त्वमस्यादिवाक्यानि अपि कर्मणः स्तुतित्वेन एव प्रमाणानि भवन्ति, न तु स्वातन्त्र्येण प्रमाणानि भवन्ति इति मीमांसकानां मतम्। तदेव अत्रोच्यते, अत्र निराक्रियते। न च अर्थवादाधिकरणन्यायात् विधिशेषत्वम्। अर्थवादाधिकरणन्यायात् यत् तत्त्वमस्यादिवाक्यानां विधिशेषत्वं मीमांसकैरुच्यते तन्न इति निराक्रियते। न च अर्थवादाधिकरणन्यायात्, अर्थवादाधिकरणे यः निर्णीतः तदनुसारेण तत्त्वमस्यादिवाक्यानां विधिशेषत्वं न वक्तुं शक्यते। कुतः इति चेत् वैषम्यात्। अर्थवादवाक्यानां तत्त्वमस्यादिवाक्यानां च वैषम्यं वर्तते। अर्थवादवाक्यापेक्षया तत्त्वमस्यादिवाक्यानि भिन्नानि वर्तन्ते। तस्मात् सः एव न्यायः अर्थवादाधिकरणन्यायः अत्र सञ्चारयितुं न शक्यते। एतदेव विस्तरेण उच्यते। स्वतः प्रयोजनवदर्था प्रतिपादकानां वायुर्वै क्षेपिष्ठा देवता इत्येवमादीनां स्वाध्यायविधिग्रहणान्यथानुपपत्या प्रयोजनवदर्थपरत्वे कल्पनीये शब्दभावनेति कर्तव्यतांश साकांक्षस्य विधेः संप्रदानभूतदेवतादिस्तुतिद्वारेण तदंशपूरकत्वात् नष्टाश्वदग्धरथन्यायेन तदुभयैकवाक्यता इति अर्थवादाधिकरणे निर्णीतम्। अर्थवादाधिकरणे किं निर्णीतम् इत्येतत् उच्यते। अस्मिन् वाक्ये अर्थवादाधिकरणे यः सिद्धान्तः सः संक्षेपेण उक्तो वर्तते। तत्र
किंचित् वाक्यं वर्तते वायुर्वै क्षेपिष्ठा देवता इति। वायुः क्षेपिष्ठा नाम क्षिप्रतमा इत्यर्थः। क्षिप्रतमा देवता, शीघ्रतमा देवता वायुः इति अस्य वाक्यस्य वाच्यः अर्थः। किन्तु वायुः क्षिप्रतमा देवता इत्यस्य ज्ञानेन अस्माकं किमपि प्रयोजनं नास्ति। तस्मात् ईदृशं वाक्यं स्वतः प्रयोजनवदर्थ अप्रतिपादकं भवति। स्वतः प्रयोजनवत् अर्थ अप्रतिपादकानां वाक्यानि एतादृशानि वाक्यानि सन्ति, बहूनि सन्ति। वायुर्वै क्षेपिष्ठा देवता, सोरोदीत् इत्यादीनि वाक्यानि बहूनि सन्ति। एतेषां वाक्यानाम् अर्थं ज्ञात्वा अस्माकं किमपि प्रयोजनं नास्ति। किन्तु प्रयोजनं नास्ति इत्यतः एतानि वाक्यानि त्यक्तव्यानि न भवन्ति। कुतो न त्यक्तव्यानि इत्युक्ते एतानि वेदवाक्यानि। वेदवाक्यानि अधिकृत्य कश्चित् विधिर्वर्तते, स्वाध्यायोध्येतव्यः इति। स्वाध्यायोध्येतव्यः इत्युक्ते समग्रः स्वाध्यायः नाम समग्रा स्वशाखा अध्येया इति तस्य अभिप्रायः। तत्र प्रयोजनवन्ति एव वाक्यानि अध्येयानि, न तु वायव्या न तु एतादृशानि वाक्यानि इति तत्र नोक्तम्। तत्र तु समग्रस्य स्वाध्यायस्य अध्ययनं विहितं वर्तते। यदि एतानि वाक्यानि स्वाध्यायविधिना अध्येयत्वेन प्रतिपादितानि तर्हि एतेषां निष्प्रयोजनत्वं वक्तुं न शक्यते। किञ्चित् प्रयोजनं वक्तव्यं भवति। अन्यथा स्वाध्यायविधिः एकदेशेन निष्प्रयोजनम् इति उक्तं भवति। तस्य परिहारार्थं सर्वस्यापि वेदवाक्यस्य किञ्चित् प्रयोजनं वक्तव्यं भवति। तदेव अत्र उच्यते, स्वाध्यायविधिग्रहणान्यथानुपपत्त्या एतान्यपि वाक्यानि स्वाध्यायविधिना गृहीतानि भवन्ति, तत् अन्यथा न उपपद्यते, नाम प्रयोजनं विना न उपपद्यते। तस्मात् प्रयोजनवदर्थपरत्वे कल्पनीये। एतेषां वाक्यानां प्रयोजनवदर्थपरत्वं नाम प्रयोजनवति कस्मिंश्चित् अर्थे एतेषां वाक्यानां तात्पर्यम् इत्येतत् कल्पनीयं भवति। कल्पनीयं भवति इत्युक्ते अवगन्तव्यं भवति। यद्यपि शब्दतः क्वचित् नोक्तं, तथापि अस्माभिः स्वबुद्ध्या एवम् अवगन्तव्यं भवति।
तर्हि एतेषां वाक्यानां प्रयोजनवदर्थस्य आकांक्षा वर्तते। एतेषां वाक्यानां प्रयोजनं वक्तव्यम् इति आकांक्षा वर्तते। किम् इति इदानीं न ज्ञायते, किन्तु किञ्चित् प्रयोजनम् अस्ति, किन्तु किञ्चित् प्रयोजनं वक्तव्यम् इत्येतावन्मात्रम् इदानीं निश्चितम्। इदानीम् अस्य वाक्यस्य समीपे एव तस्मिन्नेव प्रकरणे क्वचित् किञ्चित् विधिवाक्यं वर्तते। वायव्यं श्वेतमालभेत भूतिकामः इति विधिवाक्यम्। भूतिकामः नाम ऐश्वर्यकामः किं कुर्यात्? वायव्यं श्वेतं। वायव्यं नाम वायुदेवताम् उद्दिश्य, श्वेतं नाम श्वेतं कञ्चित् पशुं, श्वेतवर्णं कञ्चित् पशुम्, आलभेत नाम पशुयागं कुर्यात् इत्यभिप्रायः। पशोः आलभनं कुर्यात् इति विधिर्वर्तते। वायव्यं श्वेतम् आलभेत भूतिकामः इति। तत्र एतस्य अवगमनार्थम् अस्माभिः मीमांसाम् अधिकृत्य किञ्चित् ज्ञातव्यं भवति। मीमांसाशास्त्रे द्विविधा भावना उच्यते। शाब्दी भावना, आर्थी भावना इति द्विविधा भावना वर्तते। अत्र भावना इत्युक्ते भवितुर्भवनानुकूलः भावयितुर्व्यापारविशेषः इति भावनायाः लक्षणम्। एतत् मया सरलया रीत्या किञ्चित् व्याख्यायते। सम्पूर्णतः अवगन्तव्यं चेत् मीमांसाशास्त्रं पठनीयं भवति, किन्तु सरलया रीत्या इदानीं वदामि। कश्चन गुरुर्वर्तते। कश्चन गुरुः गुरुकुले सः स्वशिष्यं वदति गाम् आनय इति। गुरुः शिष्यं किं वदति? गाम् आनय इति। यदा गुरुः तथा वदति तदा शिष्यः तद्वाक्यं श्रुत्वा गवानयनरूपे व्यापारे, गवानयनरूपे कर्मणि प्रेरितो भवति। यदा शिष्यः वाक्यं शृणोति तदा सः गवानयनरूपे कर्मणि प्रेरितो भवति। मया गवानयनं करणीयम् इति प्रेरितो भवति। अनेन किं ज्ञायते इत्युक्ते गुरुणा यद्वाक्यं प्रयुक्तं गाम् आनय इति वाक्यं, तद् वाक्यं शिष्यं प्रेरयति। गुरोः वाक्यं शब्दरूपं वाक्यं शिष्यं प्रेरयति, कस्मिंश्चित् कर्मणि प्रेरयति। प्रेरयति इत्युक्ते प्रेरणारूपं व्यापारं करोति
तत् वाक्यम्। अयं प्रेरणारूपः व्यापारः वाक्येन प्रेरणारूपः यः व्यापारः क्रियते अयं व्यापारः एव शाब्दी भावना इत्युच्यते। नाम वाक्येन या प्रेरणा क्रियते किंचित कार्यं प्रति प्रेर्यते, इयं प्रेरणा एव शाब्दी भावना इत्युच्यते। नाम इयं भावना या प्रेरणा भवति सा शब्दनिष्ठा भवति। नाम शब्देन एव प्रेरणा सम्पाद्यते इत्युक्ते इयं भावना शब्दनिष्ठा भवति, विधिवाक्यनिष्ठा भवति, विधिरूपशब्दनिष्ठा भवति। तस्माद् इयं भावना शाब्दी भावना इत्युच्यते। ततः परं गाम् आनय इति वाक्यं श्रुत्वा शिष्यः किं करोति? शिष्यः मया गवानयन अनुकूलः व्यापारः करणीयः, मया गौः आनेय, तदर्थं मया कश्चित् व्यापारः करणीयः इति शिष्यः कस्मिंश्चित् व्यापारे प्रवर्तते, गवानयन अनुकूले व्यापारे प्रवर्तते। इयं प्रवृत्तिः गवानयन अनुकूले व्यापारे शिष्यस्य या प्रवृत्तिर्वर्तते, नाम गवानयन अनुकूलः शिष्यस्य यो व्यापारः वर्तते, सा आर्थी भावना इत्युच्यते। आर्थी भावना एवं मीमांसकानां परिभाषा एका शाब्दी भावना शब्दनिष्ठा भवति। ततः परं यदा पुरुषः शब्दं श्रुत्वा कस्मिंश्चित् व्यापारे प्रवर्तते, कस्मिंश्चित् कर्मणि प्रवर्तते, तदा तस्य व्यापारः आर्थी भावना इत्युच्यते। इदानीं भावनायाः अंशत्रयं वर्तते। शाब्दी भावनायाः अंशत्रयम्, आर्थी भावनायाः अपि अंशत्रयम् इत्युच्यते। अंशत्रयं नाम किं भावयेत्, केन भावयेत्, कथं भावयेत् इति त्रयः प्रश्नाः सन्ति। एतेषाम् उत्तराणि एव भावनायाः त्रयः अंशाः इत्युच्यन्ते। किं भावयेत्, तत्र शाब्दभावनायाः प्रथमः अंशः किं भावयेत् इत्यस्य प्रश्नस्य उत्तरं, सः प्रथमः अंशः साध्यम् इत्युच्यते। किं भावयेत् इत्यस्य उत्तरं भावनायाः साध्यं भवति। साध्यम् इति एकः अंशः। तत्र साध्यत्वेन
आर्थी भावना एव शाब्दी भावनायाः साध्यं भवति। आर्थी भावना नाम पुरुषस्य व्यापारः, प्रेर्यमाणस्य पुरुषस्य यः व्यापारः सः एव साध्यत्वेन अन्वेति, शाब्दी भावनायाः साध्यं भवति। द्वितीयः अंशः केन भावयेत् इत्युक्ते साधनम् इति द्वितीयः अंशः। भावनायाः साधनं किम्? शाब्दी भावनायाः साधनं भवति शब्दस्य ज्ञानं, प्रवर्तकस्य शब्दस्य। तत्र मीमांसकैः लिङ्गादि शब्दः उच्यते, लिङ् लोट् तव्यत् इत्यादयः प्रत्ययाः, तेषां ज्ञानं साधनत्वेन अन्वेति। नाम लिङ् इत्यादीनां प्रत्ययानां ज्ञानम् एव भावनायाः साधनं भवति इति मीमांसकैः व्याख्यायते। ततः परं तृतीयः अंशः कथं भावयेत् इति तृतीयः प्रश्नः। तस्य उत्तरत्वेन शाब्दी भावना विषये उच्यते अर्थवादः स्तुतिः स्तुतिरूपः अर्थवादः एव तत्र तृतीयः अंशः। कथं भावयेत् इत्यस्य उत्तरम् तदेव इति कर्तव्यता इत्युच्यते। कथं भावयेत् इत्यस्य उत्तरत्वेन यः अंशः प्राप्यते सः इति कर्तव्यता इत्युच्यते। इति कर्तव्यतांशः इति। तत्र शाब्दी भावनायाः इति कर्तव्यता अंशः कथं भावयेत् इत्यस्य आकांक्षा वर्तते। यदा कश्चित् विधिः केनचित् क्वचित् दृश्यते, यथा अत्र अस्मिन् दृष्टान्ते विधिर्वर्तते वायव्यं श्वेतमालभेत भूतिकामः इति। तत्र आलभेत इति लिङ् प्रत्ययः वर्तते, विधिलिङ् प्रत्ययः वर्तते। अस्मिन् विधिलिङ् प्रत्यये शाब्दी भावना वर्तते। नाम अयं प्रत्ययः आलभेत इत्ययं प्रत्ययः पुरुषं प्रवर्तयति। भूतिकामं कञ्चित् पुरुषं कस्मिंश्चित् कर्मणि प्रवर्तयति, प्रेरयति इत्युक्ते तस्मिन् प्रत्यये शाब्दी भावना वर्तते। तस्याः शाब्दी भावनायाः इति कर्तव्यतांशस्य आकांक्षा भवति। कथं भावयेत् नाम यः पुरुषः प्रवर्तनीयः तस्य प्रवृत्तिः कथं सम्पादनीया भवति। नाम कदाचित् करोतु इत्युक्ते कश्चन न प्रवर्तेत, तस्य कृते स्तुतिरावश्यकी भवति। यदा स्तुत्या प्रेर्यते तदा एव
सः कस्मिंश्चित् कर्मणि प्रवर्तेत, केवलेन विधिना कश्चित् न प्रवर्तेत, करोतु इति। तत्र तस्य कृते स्तुतिरप्यपेक्षते। स्तुतेः अपेक्षा वर्तते, तस्मात् इयं स्तुतिः इति कर्तव्यतात्वेन आकाङ्क्ष्यते। तत्र वायव्यं श्वेतमालभेत इति विधिः, विधिवाक्यं। तत्र शाब्दी भावना वर्तते। शाब्दी भावनायाः इति कर्तव्यतांशस्य आकाङ्क्षा वर्तते, नाम स्तुतेः आकाङ्क्षा वर्तते। इदानीं किम् अभूत्? तत्र वाक्यद्वयं वर्तते। एकं वाक्यं वायुर्वै क्षेपिष्ठा देवता इति। अस्य यः अर्थः अस्माकं भाति, यः अर्थः अस्माकं प्रतीयते, स्वार्थः, तस्य ज्ञानेन किमपि प्रयोजनं नास्ति। तस्मात् प्रयोजनवान् कश्चन अर्थः अपेक्षते तस्य वाक्यस्य। अस्य वाक्यस्य किं प्रयोजनम् इति एका आकाङ्क्षा वर्तते। इदं वाक्यं स्वार्थस्य प्रयोजनम् अपेक्षते। अन्यद्वाक्यं वर्तते विधिवाक्यं, वायव्यं श्वेतमालभेत भूतिकामः इति। अस्यापि वाक्यस्य काचिदाकाङ्क्षा वर्तते, इति कर्तव्यताकाङ्क्षा, नाम स्तुतेराकाङ्क्षा वर्तते। एवम् उभयोरपि परस्पराकाङ्क्षा अस्ति। एकस्य वाक्यस्य प्रयोजनस्य आकाङ्क्षा, प्रयोजनवत् अर्थस्य आकाङ्क्षा, अपरस्य वाक्यस्य इति कर्तव्यतायाः, स्तुतिरूपस्य इति कर्तव्यतायाः, स्तुतिरूपायाः इति कर्तव्यतायाः आकाङ्क्षा इति उभयोरपि परस्पराकाङ्क्षा वर्तते। यदा द्वयोः वाक्ययोः एकस्मिन्नेव समीपे एव पठितवतोः द्वयोर्वाक्ययोः सामीप्येन पठितयोः द्वयोर्वाक्ययोः यदा परस्पराकाङ्क्षा वर्तते, तदा तयोः अङ्गाङ्गिभावः अस्माभिरवगन्तुं शक्यते। नाम तत्र वायुर्वै क्षेपिष्ठा देवता इति वाक्यं विधिवाक्यस्य अंगत्वेन संबध्यते। तत्र कश्चन दृष्टान्तः आचार्यैरुच्यते, नष्टाश्वदग्धरथन्यायः इति। कश्चन पथिकः कस्मिंश्चित् वर्त्मनि गच्छन्नभूत्, रथेन गच्छन्नभूत्। तस्य रथः अस्ति, अश्वः अप्यस्ति आदौ, किन्तु मध्ये मार्गं तस्य रथः दग्धः कस्माश्चित् कारणात् तस्य रथो दग्धः अभूत्, भस्मसादभूत्। किन्तु अश्वः तिष्ठति, रथः गतः, अश्वः अस्ति। तदा सः पश्यति किं करणीयं मया इति। रथो नष्टः, रथो दग्धः इति चिन्ताग्रस्तः अभूत्। तदा सः तस्मिन्नेव अध्वनि
तस्मिन्नेव मार्गे कञ्चिदन्यं पुरुषं पश्यति, तस्य रथः अस्ति किन्तु अश्वः नष्टः। रथः अस्ति तस्य किन्तु अश्वः नष्टः। सोऽपि चिन्ताग्रस्तोऽस्ति, मम रथः अस्ति, अश्वः नास्ति, किं करणीयं मया, कथम् अग्रे गन्तव्यम् इति सोऽपि चिन्तयति। एवम् उभौ अपि यदा मिलितवन्तौ तदा तैः एवं ज्ञायते, एकस्य अश्वः अस्ति, अपरस्य रथः अस्ति, तर्हि किं कुर्वः? एकस्य रथेन सह अपरस्य अश्वं संयोज्य उभावपि सह एव तेनैव पथा गच्छावः। एवं उभयोरपि कार्यं सम्पादितं भवति। अयमेव नष्टाश्वदग्धरथन्यायः इत्युच्यते। उभयोरपि कस्यचित् आकांक्षा वर्तते। यदा तयोः परस्परं मेलनं भवति तदा आकांक्षा शान्ता भवति, पूर्णा भवति। तदेव अत्रोच्यते शब्द भावना इति कर्तव्यताकांक्षा साकांक्षस्य, शब्द भावना इति कर्तव्यतांश साकांक्षस्य विधेः। विधिः नाम वायव्यं श्वेतमालभेत इति विधिः। अयं विधिः साकांक्षः भवति, नाम तस्य आकांक्षा वर्तते। कस्य आकांक्षा इत्युक्ते इति कर्तव्यतांशस्य आकांक्षा भवति। तस्मात् इति कर्तव्यतांश साकांक्षः अयं विधिः। इति कर्तव्यतांशेन अयं विधिः साकांक्षः भवति। कस्य इति कर्तव्यता इत्युक्ते शब्दभावनेति कर्तव्यता। शब्दभावनायाः ये त्रयः अंशाः सन्ति तेषु एकः अंशः इति कर्तव्यतांशः, तस्य आकांक्षा भवति। तस्मात् तया आकांक्षया अयं विधिः साकांक्षो भवति, आकांक्षया युक्तो भवति। तदा समीपे किं प्राप्यते? इदं वाक्यं प्राप्यते, वायव्यं वायुर्वै क्षेपिष्ठा देवता इति इदं वाक्यं समीपे क्वचित् वर्तते। इदं वाक्यं स्तुतित्वेन अन्वेति। कीदृशी स्तुतिः इत्युक्ते सम्प्रदानभूतदेवतादिस्तुतिद्वारेण। वायुर्वै क्षेपिष्ठा देवता इति वाक्यं देवतायाः स्तुतिर्भवति, वायुदेवतायाः स्तुतिर्भवति। देवता कर्मणि संप्रदानं भवति। कुतः? यदा यज्ञः क्रियते तदा इंद्राय इदं न हविः इदं हविः, इंद्राय इति संप्रदानकारकत्वेन इंद्रः यज्ञे अंगं भवति, यज्ञस्य अंगत्वं प्राप्नोति।
देवता संप्रदानकारकत्वेन यज्ञस्य अंगत्वं भजते। तस्य संप्रदानभूतस्य देवतायाः तस्याः संप्रदानभूतायाः देवतायाः वायुदेवतायाः स्तुतिः अनेन वाक्येन सम्पाद्यते। वायुर्वै क्षेपिष्ठा देवता इत्यनेन वाक्येन सम्पाद्यते इति स्तुतिरूपेण इदं वाक्यं विधेः अंगत्वं प्राप्नोति। संप्रदानभूतदेवतादिस्तुतिद्वारेण अस्मिन् दृष्टान्ते देवतास्तुतिः अन्यत्र अन्यस्य कस्यचित् कारकस्य कर्मणः वा स्तुतिर्भवेत्। सर्वत्र देवतायाः एव स्तुतिः इति न, यजमानस्यापि स्तुतिर्भवेत्, क्वचित् ऋत्विजामपि स्तुतिर्भवेत्, क्वचित् अन्यस्य कस्यचित् कारकस्यापि स्तुतिर्भवेत्। तस्मात् आदिशब्दः वर्तते। संप्रदानभूत देवता आदि स्तुतिद्वारेण तदंशपूरकत्वात् नाम इति कर्तव्यतांशपूरकत्वात् इदम् अर्थवादवाक्यं स्तुतिद्वारेण इति कर्तव्यतांशं शब्दभावनायाः इति कर्तव्यतांशं पूरयति। नष्टाश्वदग्धरथन्यायेन तदुभयैकवाक्यता एवं तयोः उभयोः वाक्ययोः नष्टाश्वदग्धरथन्यायेन उभयाकांक्षपूरकत्वात् उभयोः एकवाक्यता भवति। नाम उभौ अपि मिलित्वा एकम् एव कर्म बोधयतः इति तयोः एकवाक्यता भवति। उभयैकवाक्यता इति एतत् अर्थवादाधिकरणे निर्णीतम्। नाम अर्थवादाधिकरणे यदि वेदे क्वचित् कस्यचित् वाक्यस्य प्रयोजनवान् कश्चन अर्थः नास्ति तर्हि स्तुतिरूपेण वा निन्दारूपेण वा कस्यचित् विधेः अंगत्वेन केनचित् विधिना सह तस्य एकवाक्यता सम्पादनीया। तस्मात् तादृशस्य वाक्यस्य स्वार्थे एव प्रामाण्यं नास्ति इत्येतत् अर्थवादाधिकरणे निर्णीतम्। पूर्वपक्षी ब्रूयात् तथैव तत्त्वमस्यादिवाक्ये अपि तत्त्वमस्यादिवाक्यानाम् अपि केनचित् विधिना सह एकवाक्यता भवेत् इति पूर्वपक्षी ब्रवीति। कथम् एकवाक्यता भवेत्? तत्र कर्माणि सन्ति, कर्मणां यजमानो वर्तते, तत्त्वमसि इति कर्मणां यजमानः स्तूयते इति यजमानस्य स्थावकत्वेन तत्त्वमस्यादिवाक्यानां विधिशेषत्वं विधिभिः विधिवाक्यैः एकवाक्यता इति पूर्वपक्षिणः आशयः। किन्तु सिद्धान्ती ब्रूते अर्थवादाधिकरणन्यायः वायुर्वै क्षेपिष्ठा देवता इत्यादिषु वाक्येषु सम्यक्
तत्र तु अर्थवादाधिकरणन्यायः योजयितुं शक्यते। कुतः तेषां प्रयोजनवान् कश्चन अर्थः न प्रतीयते इत्यतः तेषां विधिशेषत्वं वक्तुं शक्यते अर्थवादाधिकरणन्यायेन। किन्तु तत्त्वमस्यादिवाक्यानां तथा नास्ति। कुतः तेषां स्वतः एव प्रयोजनवान् अर्थः अस्ति। तेषाम् अर्थस्य ज्ञानेन एव परमपुरुषार्थस्य मोक्षस्य सिद्धिर्भवति। तस्मात् तत्त्वमस्यादिवाक्यानि प्रयोजनवदर्थसाकाङ्क्षाणि न भवन्ति। प्रयोजनवतः अर्थस्य आकाङ्क्षा तेषां नास्ति इत्येव एतेषां वाक्यानां वैषम्यम्। वायुर्वै क्षेपिष्ठा देवता इति वाक्यापेक्षया तत्त्वमस्यादिवाक्यानाम् इदमेव वैषम्यम्। किं वैषम्यम्? वायुर्वै क्षेपिष्ठा देवता इत्यस्य वाक्यस्य अर्थस्य किमपि प्रयोजनं न दृश्यते। किन्तु तत्त्वमसीति वाक्यस्य अर्थस्य ज्ञानेन अर्थस्य ज्ञानादेव प्रयोजनं प्राप्यते इति। वेदान्तवाक्यजन्यज्ञानाच्च साक्षादेव परमानन्दप्राप्तिः निःशेषदुःखनिवृत्तिश्च पुरुषार्थो लभ्यते इति निराकाङ्क्षत्वात् न अन्यशेषत्वसंभावना। वेदान्तवाक्यजन्यज्ञानात् वेदान्तवाक्यैः यज्ञानं जन्यते साक्षादेव इत्युक्ते कर्मसम्बन्धं विना एव। कर्मसम्बन्धं विना एव अथवा अदृष्टम् अद्वारीकृत्य इति व्याख्यानम्। तत्त्वमसि वाक्यज्ञानानन्तरम् अदृष्टं जायते, पुण्यं जायते, ततः परं तस्य फलं प्राप्यते इति नास्ति। तस्य साक्षादेव फलं भवति। कीदृशं फलं? परमानन्दप्राप्तिः भवति। निःशेषदुःखनिवृत्तिश्च अशेषदुःखनिवृत्तिः इति पुरुषार्थः नाम परमपुरुषार्थः मोक्षः परमानन्दप्राप्तिरूपः निःशेषदुःखनिवृत्तिरूपः मोक्षः परमपुरुषार्थः ज्ञानादेव साक्षात् जायते लभ्यते इति निराकाङ्क्षत्वात् इत्युक्ते विधिवाक्याकाङ्क्षारहितत्वात्। अस्य प्रयोजनवदर्थसिद्ध्यर्थं कस्यचित् विधिवाक्यस्य आकाङ्क्षा नास्ति। तस्मात् न अन्यशेषत्वसंभावना। वेदान्तवाक्यानाम् अन्यशेषत्वसंभावना नास्ति। नाम अन्यानां वाक्यानाम् एतानि वाक्यानि वेदान्तवाक्यानि तत्त्वमस्यादिवाक्यानि शेषाणि न भवन्ति। प्रत्युत इदानीं सिद्धान्ती
कञ्चित् प्रौढवादं भजते। पूर्वपक्षिणा किमुक्तं? वेदान्तवाक्यानि विधिशेषाणि इति। किन्तु सिद्धान्ती ब्रवीति वेदान्तवाक्यानि विधेः अंगानि न भवन्ति, प्रत्युत विधयः एव वेदान्तवाक्यस्य अंगानि भवन्ति इति। प्रत्युत नाम तद् वैपरीत्येन, पूर्वपक्षिणा यदुक्तं तद्वैपरीत्येन विधयः एव तच्छेषतां भजन्ते, नाम वेदान्तवाक्यशेषतां भजन्ते, तत्त्वमस्यादिवाक्यशेषतां भजन्ते। कथमित्युक्ते अन्तःकरणशुद्धिद्वारा। तमेतं वेदानुवचनेन ब्राह्मणा विविदिषन्ति, यज्ञेन दानेन तपसा अनाशकेन इत्येतत् स्पष्टम्। यज्ञानि कर्मकाण्डे यानि यज्ञादीन्युक्तानि तेषां प्रयोजनं विविदिषा प्राप्तिः, सत्त्वशुद्धि प्राप्तिः, तद्वारा ज्ञानप्राप्तिः इत्यवगम्यते। तस्मात् विधयः एव तच्छेषतां, नाम तत्त्वमस्यादि वाक्यशेषतां भजन्ते। वेदान्तवाक्यस्य गौणत्वं प्राप्नुवन्ति। तस्मात् पूर्वपक्षिणा यदुक्तं पठामः। तस्मात् प्रयोजनवत् अबाधिताज्ञातज्ञापकत्वेन वेदान्तानां स्वत एव प्रामाण्यात् अस्त्येव ब्रह्म इति न मीमांसकमतसिद्धिः। तस्मात् प्रयोजनवत् अबाधित अज्ञात ज्ञापकत्वेन वेदान्तानां, कस्य वाक्यस्य स्वतः एव प्रामाण्यं वर्तते इत्युच्यते? यस्य वाक्यस्य यत् वाक्यं कञ्चित् अर्थं ज्ञापयति, यद् वाक्यं कञ्चित् अर्थं ज्ञापयति तद्वाक्यं प्रमाणमिति वक्तुं शक्यते वा इति चेत् न। यदि वाक्यं यत्किञ्चिदर्थं प्रतिपादयति तर्हि तत् प्रमाणम् इति वक्तुं न शक्यते। तद्वाक्यं यम् अर्थं प्रतिपादयति तत् अज्ञातं भवेत् इति एकः नियमः। अज्ञातम् अज्ञातार्थप्रतिपादकं भवेत्। अपि च तदज्ञातं यदर्थं तत् प्रमाणान्तरैः अबाधितं भवेत्। अबाधित अज्ञात ज्ञापकत्वम्। अपि च सः अर्थः, वाक्येन यः अर्थः प्रतिपादितः सः अर्थः प्रयोजनवान् भवेत्, तस्य किञ्चित् प्रयोजनं भवेत्। तदा एव तत् वाक्यं स्वार्थे प्रमाणम् इति वक्तुं शक्यते। प्रयोजनवत् अबाधित अज्ञात ज्ञापकत्वेन इति वाक्यस्य स्वार्थे प्रामाण्ये एते त्रयः घटकाः सन्ति। एतानि त्रीणि घटकानि सन्ति। प्रयोजनवत्वम्, अबाधितत्वम्, अज्ञातत्वम् इति। प्रयोजनवत् अबाधित अज्ञात ज्ञापकत्वेन ईदृशं प्रामाण्यं वेदान्तवाक्यानां वर्तते। नाम वेदान्तवाक्यैः यः अर्थः प्रतिपाद्यते
जीवब्रह्म ऐक्यरूपः सः अज्ञातः अर्थः नाम प्रमाणान्तरैः न ज्ञायते। प्रमाणान्तरैः अज्ञातः अर्थः अपि च प्रमाणान्तरैः अबाधितोऽपि भवति। प्रत्यक्षादिभिः प्रमाणैः अयम् अर्थः न बाधितो भवति। अपि च अस्य अर्थस्य ज्ञानेन प्रयोजनम् अपि अस्ति। तस्मात् वेदान्तानां स्वतः एव प्रामाण्यात्, वेदान्तवाक्यानां स्वतः एव प्रामाण्यं वर्तते। स्वतः एव इत्युक्ते विध्येकवाक्यतां विना इत्यर्थः। विधिसापेक्षत्वं विना एव एतेषां प्रामाण्यं वर्तते। तस्मात् अस्त्येव ब्रह्म। तस्मात् वेदान्तवाक्यैः यद् ब्रह्म प्रतिपाद्यते तत् ब्रह्म अस्ति एव। नाम ब्रह्मणि वेदान्ताः प्रमाणानि भवन्ति, वेदान्तवाक्यानि प्रमाणानि भवन्ति। तस्मात् ब्रह्म अस्ति इति न मीमांसकमतसिद्धिः इति मीमांसकानां मतं निरस्तं भवति। मीमांसकैः यदुक्तमासीत् वेदान्ताः ब्रह्मणि न प्रमाणं कुतः तेषां स्वार्थे प्रामाण्यं नास्ति इति अर्थवादाधिकरणन्यायमाश्रित्य यद्मीमांसकैरुक्तं तदिदानीं प्रत्युक्तम्। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ श्रीगुरुभ्यो नमः। हरिः ॐ।